ब्रह्मजज्ञानं प्रथमं पुरस्तात् ब्रह्मजज्ञानं प्रथमं पुरस्तात् विषीमतः सुरुचो वेन आवह स बुद्धिया उपमा अस्य विष्ठाः ततश्च योनिमसतश्च विवः पिता विराजामृषभोरयीनाम् अन्तरिक्षं विश्वरूप आविवेश तमर्कैरभ्यच्छन्ति वत्सम् ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवानजनयत् ब्रह्मविश्वमिदं जगत् ब्रह्मणः क्षत्रं निर्मितं ब्रह्मब्राह्मण आत्मना अन्तरस्मिन्निमे लोकाः अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठं तेन कोऽर्हति स्पर्धितुं ब्रह्मन् देवास्त्रयस्त्रिगुंशत् ब्रह्मन्निन्द्रप्रजापति ब्रह्मन् हविष्वा भूतानि नावीवान्तः समाहिता चतस्र आशाः प्रचरन्त्वग्नयः इमन्नो यज्ञन्नयतु प्रजानन् घृतं पिन्वन्न जरगं सुवीर्यम् ब्रह्मसमिद्भवत्याहुतीनाम् ॐ शान्तिः हरिः ॐ तत्सत् श्रीकृष्णार्पणमस्तु।